हरि ओम ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्री भगवान उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छद्रः स एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते तपो जनः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं विद्यासुरनिश्चयान् आहारस्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेदमिमं शृणु आयुः सत्त्वबलारोग्यश्च प्रीतिविवर्धनाः रस्यास्निग्धस्थिरारिद्र्याः आहारः सात्विकप्रियाः कट्वं ललवणात्युष्ण कृष्णरुक्षविलाहिनाः आहाराराजसश्रेष्ठाः शोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियं बफुलाकाङ्क्षिभिर्युण्यः विधिदृष्टो य युज्यते यष्टव्यमेवति मनः समादाय स सात्विकाः अभिसन्धाय तु फलं दम्बार्थमपि चैव यत् इत्यते भरतश्रेष्ठ तम्यन्यं विद्धिराजसं विधिहीनमसुष्टान्नं मन्त्रेण मदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यासनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्वविनिग्रह भावशुद्धिरिद्येतत् तपमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्बेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं मूढग्राहेणात्मनूय क्रीडया क्रियते तपः परस्योच्चाटनार्थं वा तत्तामसमुदारतम् दातव्यमिति यद्ध्यानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतं अदेशकाले अध्यानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदारतम् ॐ तत्सदिति निर्देशः ब्राह्मणास्त्रिविधाः स्मृताः ब्राह्मणास्तेन वेदाश्च यज्ञश्च वीताः पुरा तस्मादुमित्युदारित्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम्।
तदित्यन विसन्धाय फलं यज्ञतपः क्रियां दानक्रियाश्च विविधाः क्रियन्ते मोक्षकांक्षिभिः सद्भावे साधुभावे च सदित्ये तत्प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तत्तं कृतं च यत् असदत्युच्यते पार्थ न च तत्प्रेत्यनो इह ॐ तत्सत् इति श्रीभगवद्गीतासु उपनिषासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः।